ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरितिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथिता सूर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे प्रथमः पाठः गतपाठः प्रवृत्तः। अस्मिन् प्रथमे पाठे गणस्य अस्य आरम्भः अस्माभिः कृतः। तत्र चुरस्तेये इति धातुना सह तत्र स्वार्थे णिच् प्रत्यय विधायकं तत्र सूत्रं वयं पठितवन्तः। सत्यापपाशरूपवीणातूलश्लोकसेनालोमत्वचवर्मवर्णचूर्णचुरादिभ्यो णिच् इति। अस्य सूत्रस्य अर्थः तत्र दृष्टः एव, यत् एभ्यः णिच् स्यात् इति। ततः चूर्णान्तेभ्यः नाम सत्याप इत्यत आरभ्य चूर्णान्ताः ये सन्ति शब्दाः अत्र पठिताः तेभ्योऽपि तत्र उक्तं प्रातिपदिकात् धात्वर्थे बहुलम् इति वक्ष्यमाणेन णिच् सिद्धः एव भवति। अतः पुनः सत्यापादीनां ग्रहणं कुतः सूत्रे इति चेत् इत्येव सिद्धे तेषाम् इह ग्रहणं प्रपञ्चार्थम् इत्युक्तं। चुरादिभ्यस्तु स्वार्थे इति चापि तत्र उक्तं। नाम एतेषां तत्र नाम तत्करोति तथा चष्टे इत्येतस्मिन् अर्थे एव अयं प्रत्ययः यद्यपि प्रातिपदिकात् धात्वर्थे बहुलमिति गणसूत्रेणैव सिद्धः भवति, तथापि अत्र विस्तारार्थम् अथवा स्पष्टतार्थम् एतेषां ग्रहणमत्र कृतं वर्तते। चुरादिगणे पठिताः ये धातवः सन्ति तेभ्यस्तु स्वार्थे एव अयं प्रत्ययो भवति इत्युक्तम्। तदनन्तरं चोरयति इति रूपं साधितं। ततश्च उभयपदित्वम् अत्र चुरादिगणे पठितानां धातूनां भवति इति कृत्वा णिचश्च इति तत्र सूत्रम् अग्रिमम् अस्माभिः पठितम्। णिजन्तात् आत्मनेपदं स्यात् कर्तृगामिनि क्रियाफले इति अस्य सूत्रस्य अर्थः दृष्टः। चोरयति चोरयते, चोरयामास, चोरयित, चोर्यात्, चोरयिषीष्ट इत्यादीनि इमानि सर्वाणि अपि उदाहरणानि तत्र दृष्टानि। ततः लुङि अपि विशेषः यः पूर्वं भुवादिगणे पठितः आसीत् सः अत्र स्मृतः। णिश्चिदुसृभ्यः कर्तृचङ् इत्यनेन चङ् भवति, अणौचङ्ग्युपधाया ह्रस्वः इत्यनेन ह्रस्वः भवति। किञ्च हलादिशेषः इत्यादिकं कार्यं कृत्वा सन्वद्भावानन्तरं दीर्घोलकोः इति अभ्यासदीर्घोऽपि भवति इत्युक्तम्। अतः अचूचुरता इति रूपद्वयं साधितं। ततः परं चितिस्मृत्याम् इति धातुः पठितः। इदित् अयं धातुः भवति। चिन्तयति, अचिचिन्तत् इत्यादीनि रूपाणि अत्र साधितानि। तत्र विशेषः दृष्टः यत् चिन्त इति पठितव्ये इति करणं णिचः पाक्षिकत्वे लिङ्गं भवति इति तत्र पठितं। तेन चिन्त्यात्, चिन्त्यते इत्यादौ न लोपो न इति तत्र उक्तं। चिन्तति, चिन्तेत् इति पाक्षिकत्वं नाम विकल्पेन णिचि सति पक्षे एतादृशानि रूपाणि अपि लभ्यन्ते, णिज्रहितानि चिन्तति, चिन्तेत् इत्यादीनि। एतच्च ज्ञापकं सामान्यापेक्षं भवति इति कैश्चिदुच्यते। अतएकल्मध्ये इत्यत्र वृत्तिकृता जगाणजगणतुः इति उदाहृतत्वात् वृत्तिकारस्य एवं तत्र मतं पुरस्कृत्य इति केषाञ्चन मतं पुरस्कृत्य प्रतिपादितम्।
विशेषापेक्षम् इति अपरे, नाम एतद् ज्ञापकं विशेषापेक्षं भवति इति, नाम चिति इति धातुमादाय अथवा चिति इति धातोः कृते एव इदं ज्ञापकं वर्तते इति अपरे केचन विद्वांसः मन्वते। अतः अन्यत्र तु एषा व्यवस्था न भवति इति। अत एव आधृषाद्वा इत्यस्य न वैयर्थ्यम् अत्रैव वस्तुतः ग्रन्थकारस्य अभिमतं स्वारस्यं वा वर्तते। तदनन्तरं यत्रि सङ्कोचे इति धातोः यन्त्रयति इत्यादीनि रूपाणि दृष्टानि। तत्र यन्त्र इति पठितुं शक्यम् इत्युक्तं। यत्तु इदितुकरणात् यन्त्रतीति माधवेन उक्तं तच्चिन्त्यं तथा नास्ति, अथवा तत्र चिन्तनं कर्तव्यं, प्रयोगाः द्रष्टव्याः इति उक्तम्। अपि च एवम् अग्रे कुद्रि, तत्रि, मत्रि इत्यादयः धातवः इदितः आगमिष्यन्ति। तेषां स्थाने अपि यदि कुन्द्र, तन्द्र, तन्त्र, मन्त्र इत्यादयः इत्येवं रीत्या एव एते धातवः अपि पठ्येरन् तर्हि सम्यगेव भवति इति तत्र उक्तम्। ततः गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। पठितुं शक्यमिति नलोपाभावस्तु इदित्वस्य न फलं, नकारस्य उपधात्वाभावेन नलोपस्य अप्रसक्तेरिति भावः, तच्चिन्त्यमिति यन्त्र्याद् इति अणिजन्ते सत्यपि नकारस्य अनुपधात्वादेव लोपाप्रसक्त्या इत्वस्य प्रयोजनाभावादिति भावः। एवं कुद्रि अनृतभाषणे, तत्रि कुटुम्बधारणे, मत्रिगुप्तभाषणे इति चुरादौ पठिष्यमाणेष्वपि इदित्वं त्यक्तुं शक्यमित्यर्थः इति तत्र एतावत्पर्यन्तश्च भागः व्याख्यायाः अपि अस्माभिः पठितः। अयं प्रथमः पाठः चुरादिप्रकरणस्य प्रवृत्तः। अधुना तावत् अस्माकं क्रमे द्वितीयः पाठः चुरादिप्रकरणस्यास्य आरब्धो भवति। तत्र द्वितीये अस्मिन् पाठे अग्रिमः धातुः पठनीयः अस्ति। सः च भवति स्फुटि इति मूले प्रदत्तः वर्तते। स्फुटि परिहासे, परिहासार्थकः अयं धातुः भवति। तत्र मूले कथयति स्फुण्डयति, इदित्करणात् स्फुण्डति। इदित्करणं क्रियते चेत् स्फुण्डति, नाम इदित्करणमत्र उच्यते इति तर्हि स्फुण्डति इति भवति। तदेव यथा पूर्वं विचारितं खलु चिति धातुविषये, नाम चिन्त इति पठितव्ये इदित्करणं णिचः पाक्षिकत्वे लिङ्गम् इति। अतः प्रकृतेपि इदित्करणं कृतं वर्तते इति कृत्वा, नाम इदित्करणं प्रयोजनं निष्प्रयोजनं खलु इति खलु पूर्वं प्रतिपादितं वा न वा? अतः सः सर्वोऽपि सिद्धान्तः अत्र चिन्तनीयः, स्मर्तव्यः। तदेव तत्र किमुक्तमासीत्, ननु इदित्करणं मास्तु प्रक्रियालाघवात् चिन्तस्मृत्याम् इत्येव उच्यतां, न च नलोपनिवृत्त्यर्थम् इदमिति वाच्यं। चिन्तयति चिन्तयाञ्चकार इत्यादौ णिचः क्ङित्वाभावादेव नलोपस्य प्रसक्तेः, न च णिचभावे आशीर्लिङि चिन्त्यादिति कर्मलकारे यदि चिन्त्यते इत्यत्र च नलोपनिवृत्त्यर्थम् इदित्वम् इति शङ्क्यम्। चुरादिणिचः नित्यत्वेन णिचं विना केवलात् चिन्त्या चिन्त्यते इति प्रयोगस्य षष्ठिङ्गायमानत्वात् आह चिन्त्येति इति। अतः यत्र यत्र अग्रे इदित्करणं दृश्यते धातौ तत्र तत्र सर्वत्रापि सः सिद्धान्तः स्मर्तव्यः, नाम पाक्षिकम् अत्र णिचं पश्येम इति। समीचीनम्। अस्तु, तर्हि णिचः पक्षे लटि। स्फुण्डयति, स्फुण्डयतः, स्फुण्डयन्ति, स्फुण्डयसि, स्फुण्डयथः, स्फुण्डयथ, स्फुण्डयामि, स्फुण्डयावः, स्फुण्डयामः। आत्मनेपदपक्षे स्फुण्डयते, स्फुण्डयेते, स्फुण्डयन्ते, स्फुण्डयसे, स्फुण्डयेथे, स्फुण्डयध्वे, स्फुण्डये, स्फुण्डयावहे, स्फुण्डयामहे। णिचः अभावपक्षे स्फुण्डति,
स्फुण्डतः स्फुण्डन्ति स्फुण्डसि स्फुण्डत्थः स्फुण्डथ स्फुण्डामि स्फुण्डावः स्फुण्डामः आत्मनेपदपक्षे स्फुण्डते स्फुण्डेते स्फुण्डन्ते स्फुण्डसे स्फुण्डेथे स्फुण्डध्वे स्फुण्डे स्फुण्डावहे स्फुण्डामहे लिट्लकारे तत्र णिचः पक्षे परस्मैपदे स्फुण्डयान् चकार स्फुण्डयान् चक्रतुः स्फुण्डयान् चक्रुः स्फुण्डयान् चकर्थ स्फुण्डयान् चक्रतुः स्फुण्डयान् चक्र स्फुण्डयान् चकार स्फुण्डयान् चकर स्फुण्डयान् चक्रुः स्फुण्डयान् चकृम ततः भुवः अनुप्रयोगः स्फुण्डयां बभूव स्फुण्डयां बभूवतुः स्फुण्डयां बभूवुः स्फुण्डयां बभूविथ स्फुण्डयां बभूवथुः स्फुण्डयां बभूव स्फुण्डयां बभूव स्फुण्डयां बभूविव स्फुण्डयां बभूविम असः अनुप्रयोगे स्फुण्डयामास स्फुण्डयामासतुः स्फुण्डयामासुः स्फुण्डयामास स्फुण्डयामासिथ नैव स्फुण्डया मध्यमपुरुषे स्फुण्डयामासिथ स्फुण्डयामासथुः स्फुण्डयामास स्फुण्डयामास स्फुण्डयामासिव स्फुण्डयामासिम एवं खलु ततः लीटि णिचः अभावपक्षे पुस्फुण्ड परस्मैपदे पुस्फुण्ड पुस्फुण्डतुः पुस्फुण्डुः पुस्फुण्डिथ पुस्फुण्डथुः पुस्फुण्ड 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 पुस्फुण्डिव पुस्फुण्डिम आत्मनेपदपक्षे पुस्फुण्डे पुस्फुण्डः पुस्फुण्डाते पुस्फुण्डिरे पुस्फुण्डिषे पुस्फुण्डाथे पुस्फुण्डिध्वे पुस्फुण्डे पुस्फुण्डिवहे पुस्फुण्डिमहे लुटि परस्मैपदे णिचः पक्षे स्फुण्डयिता स्फुण्डयितारौ स्फुण्डयितारः स्फुण्डयितासि स्फुण्डयितासा स्फुण्डयितास्थः स्फुण्डयितास्थः स्फुण्डयितास्मि स्फुण्डयितास्वः स्फुण्डयितास्मः ततः आत्मनेपदपक्षे स्फुण्डयिता स्फुण्डयितारौ स्फुण्डयितारः स्फुण्डयितासे स्फुण्डयितासाथे स्फुण्डयिताध्वे स्फुण्डयिताहे स्फुण्डयितास्वहे स्फुण्डयितास्महे इदानीं णिचः अभावपक्षे परस्मैपदे स्फुण्डिता स्फुण्डितारौ स्फुण्डितारः स्फुण्डितासि स्फुण्डितास्थः स्फुण्डितास्थः स्फुण्डितास्मि स्फुण्डितास्वः स्फुण्डितास्मः ततश्च आत्मनेपदपक्षे स्फुण्डिता स्फुण्डितारौ स्फुण्डितारः स्फुण्डितासे स्फुण्डितासाथे स्फुण्डिताध्वे स्फुण्डिताहे स्फुण्डितास्वहे स्फुण्डितास्महे लृट्लकारे णिचः पक्षे परस्मैपदे स्फुण्डिष्यति स्फुण्डयिष्यति स्फुण्डयिष्यतः स्फुण्डयिष्यन्ति स्फुण्डयिष्यसि स्फुण्डयिष्यथः स्फुण्डयिष्यथ स्फुण्डयिष्यामि स्फुण्डयिष्यावः स्फुण्डयिष्यामः आत्मनेपदे स्फुण्डयिष्यते स्फुण्डयिष्येते स्फुण्डयिष्यन्ते स्फुण्डयिष्यसे स्फुण्डयिष्येथे स्फुण्डयिष्यध्वे स्फुण्डयिष्ये स्फुण्डयिष्यावहे स्फुण्डयिष्यामहे निजभावपक्षे स्फुण्डिष्यति स्फुण्डिष्यतः स्फुण्डिष्यन्ति स्फुण्डिष्यसि स्फुण्डिष्यथः स्फुण्डिष्यथ स्फुण्डिष्यामि स्फुण्डिष्यावः स्फुण्डिष्यामः आत्मनेपदपक्षे स्फुण्डिष्यते स्फुण्डिष्येते स्फुण्डिष्यन्ते स्फुण्डिष्यसे स्फुण्डिष्येथे स्फुण्डिष्यध्वे स्फुण्डिष्ये स्फुण्डिष्यावहे स्फुण्डिष्यामहे लोटि परस्मैपदे णिचः पक्षे स्फुण्डयतु स्फुण्डयतात् स्फुण्डयतां स्फुण्डयन्तु स्फुण्डय स्फुण्डयतात् स्फुण्डयतं स्फुण्डयत स्फुण्डयानि स्फुण्डयाव स्फुण्डयाम ततः आत्मनेपदपक्षे स्फुण्डयतां स्फुण्डयेतां स्फुण्डयन्तां स्फुण्डयस्व स्फुण्डयेथां स्फुण्डयध्वं स्फुण्डयै स्फुण्डयावहै स्फुण्डयामहै णिचः अभावपक्षे परस्मैपदे स्फुण्डतु स्फुण्डतात् स्फुण्डतु स्फुण्डतां स्फुण्डन्तु एवं खलु स्फुण्डतं स्फुण्डत स्फुण्डानि स्फुण्डाव स्फुण्डाम आत्मनेपदपक्षे स्फुण्डतां स्फुण्डेतां स्फुण्डन्तां स्फुण्डस्व स्फुण्डेथां स्फुण्डध्वं स्फुण्डै स्फुण्डावहै स्फुण्डामहै ततः लङ्लकारे
णिचः पक्षे परस्मैपदे अस्फुण्डयत् अस्फुण्डयताम् अस्फुण्डयन् अस्फुण्डयः अस्फुण्डयतम् अस्फुण्डयत अस्फुण्डयम् अस्फुण्डयाव अस्फुण्डयाम। आत्मनेपदपक्षे अस्फुण्डयत अस्फुण्डयेताम् अस्फुण्डयन्त अस्फुण्डयथाः अस्फुण्डयेथाम् अस्फुण्डयध्वम् अस्फुण्डये अस्फुण्डयावहि अस्फुण्डयामहि। समीचीनं। ततः आम् अग्रे एवं णिचः अभावपक्षे अस्फुण्डत् अस्फुण्डताम् अस्फुण्डन् अस्फुण्डः अस्फुण्डतम् अस्फुण्डत अस्फुण्डम् अस्फुण्डाव अस्फुण्डाम इति परस्मैपदे आत्मनेपदपक्षे अस्फुण्डत अस्फुण्डेताम् अस्फुण्डन्त अस्फुण्डथाः अस्फुण्डेथाम् अस्फुण्डध्वम् अस्फुण्डे अस्फुण्डावहि अस्फुण्डामहि। विधिलिङ्गि णिचः पक्षे परस्मैपदे स्फुण्डयेत् स्फुण्डयेतां स्फुण्डयेयुः स्फुण्डयेः स्फुण्डयेतं स्फुण्डयेत स्फुण्डयेयं स्फुण्डयेव स्फुण्डयेम। ततः आत्मनेपदपक्षे स्फुण्डयेत स्फुण्डयेतां स्फुण्डयेयातां स्फुण्डयेरन् स्फुण्डयेथाः स्फुण्डयेयाथां स्फुण्डयेध्वम् स्फुण्डयेय स्फुण्डयेवहि स्फुण्डयेमहि। णिचः अभावपक्षे परस्मैपदे स्फुण्डेत् स्फुण्डेतां स्फुण्डेयुः स्फुण्डेः स्फुण्डेतं स्फुण्डेत स्फुण्डेयं स्फुण्डेव स्फुण्डेम। ततः विधिलिङ्गि णिचः अभावपक्षे आत्मनेपदे स्फुण्डेत स्फुण्डेयातां स्फुण्डेरन् स्फुण्डेथाः स्फुण्डेयाथां स्फुण्डेध्वम् स्फुण्डेय स्फुण्डेवहि स्फुण्डेमहि। समीचीनम्। आशीर्लिङ्गि परस्मैपदपक्षे स्फुण्ड्यात् स्फुण्ड्यास्तां स्फुण्ड्यासुः स्फुण्ड्याः स्फुण्ड्यास्तं स्फुण्ड्यास्त स्फुण्ड्यासं स्फुण्ड्यास्व स्फुण्ड्यास्म। अत्र उभयथापि सदृशमेव रूपं, यतोहि णिचः लोपः भवति। आत्मनेपदपक्षे स्फुण्डयीशीष्ट स्फुण्डयीशीष्यास्तां स्फुण्डयीशीष्यीरन् स्फुण्डयीशीष्ठाः स्फुण्डयीशीयास्तां स्फुण्डयीशीष्ठ्वम् स्फुण्डयीशीय स्फुण्डयीशीवहि स्फुण्डयीशीमहि। ततः लुङि परस्मैपदपक्षे अपुस्फुण्डत् अपुस्फुण्डताम् अपुस्फुण्डन् अपुस्फुण्डः अपुस्फुण्डतम् अपुस्फुण्डत अपुस्फुण्डम् अपुस्फुण्डाव अपुस्फुण्डाम। आत्मनेपदपक्षे अपुस्फुण्डत अपुस्फुण्डेताम् अपुस्फुण्डन्त अपुस्फुण्डथाः अपुस्फुण्डेथाम् अपुस्फुण्डध्वम् अपुस्फुण्डे अपुस्फुण्डावहि अपुस्फुण्डामहि। अत्र णिचः अभावपक्षे अस्फुण्डत् अस्फुण्डताम् अस्फुण्डन् अस्फुण्डः अस्फुण्डतम् अस्फुण्डत अस्फुण्डम् अस्फुण्डाव अस्फुण्डाम। आत्मनेपदपक्षे अस्फुण्डत अस्फुण्डेताम् अस्फुण्डन्त अस्फुण्डथाः अस्फुण्डेथाम् अस्फुण्डध्वम् अस्फुण्डे अस्फुण्डावहि अस्फुण्डामहि। लृङि परस्मैपदपक्षे णिचः अभावे अस्फुण्डिष्यत् अस्फुण्डिष्यताम् अस्फुण्डिष्यन् अस्फुण्डिष्यः अस्फुण्डिष्यतम् अस्फुण्डिष्यत अस्फुण्डिष्यम् अस्फुण्डिष्याव अस्फुण्डिष्याम। आत्मनेपदपक्षे अस्फुण्डिष्यत अस्फुण्डिष्येताम् अस्फुण्डिष्यन्त अस्फुण्डिष्यथाः अस्फुण्डिष्येथाम् अस्फुण्डिष्यध्वम् अस्फुण्डिष्ये अस्फुण्डिष्यावहि अस्फुण्डिष्यामहि। णिचः अभावपक्षे अस्फुण्डिष्यत् अस्फुण्डिष्यताम् अस्फुण्डिष्यन् अस्फुण्डिष्यः अस्फुण्डिष्यतम् अस्फुण्डिष्यत अस्फुण्डिष्यम् अस्फुण्डिष्याव अस्फुण्डिष्याम। आत्मनेपदपक्षे अस्फुण्डिष्यत अस्फुण्डिष्येताम् अस्फुण्डिष्यन्त अस्फुण्डिष्यथाः अस्फुण्डिष्येथाम् अस्फुण्डिष्यध्वम् अस्फुण्डिष्ये अस्फुण्डिष्यावहि अस्फुण्डिष्यामहि इति इमानि रूपाणि स्फुडि इति धातोः भवन्ति। इदानीम् अग्रे पश्यामः कः अस्ति विशेषः। तत्र कथयति स्फुटि इति पाठान्तरम् इति कथयति। नाम तत्र स्फुडि इति टकारः डकारः श्रूयते धातुः, परन्तु टकारः अपि
क्वचित् पाठे दृश्यते। तथा चेत् स्फुण्टयति स्फुण्टयतः स्फुण्टयन्ति इत्यादीनि रूपाणि अस्माभिः अवगन्तव्यानि। समीचीनं। स्फुण्टयति स्फुण्टयतः स्फुण्टयन्ति स्फुण्टयसि स्फुण्टयथः स्फुण्टयथः स्फुण्टयामि स्फुण्टयावः स्फुण्टयामः स्फुण्टयते स्फुण्टयेते स्फुण्टयन्ते स्फुण्टयसे स्फुण्टयेथे स्फुण्टयध्वे स्फुण्टये स्फुण्टयावहे स्फुण्टयामहे स्फुण्टति स्फुण्टतः स्फुण्टन्ति स्फुण्टसि स्फुण्टथः स्फुण्टथः स्फुण्टामि स्फुण्टावः स्फुण्टामः स्फुण्टते स्फुण्टेते स्फुण्टन्ते स्फुण्टसे स्फुण्टेथे स्फुण्टध्वे स्फुण्टे स्फुण्टावहे स्फुण्टामहे इति इमानि रूपाणि लट्लकारे लिटि स्फुण्टयाञ्चकार स्फुण्टयाञ्चक्रतुः स्फुण्टयाञ्चक्रुः स्फुण्टयाञ्चकृथ चकर्थ स्फुण्टयाञ्चकृथुः स्फुण्टयाञ्चक्र स्फुण्टयाञ्चकार स्फुण्टयाञ्चकर स्फुण्टयाञ्चकृव स्फुण्टयाञ्चकृम इति इमानि च रूपाणि क्रियः धातोः अनुप्रयोगे भवन्ति। भुवः अनुप्रयोगे स्फुण्टयां बभूव स्फुण्टयां बभूवतुः स्फुण्टयां बभूवुः स्फुण्टयां बभूव स्फुण्टयां बभूविथ स्फुण्टयां बभूवथुः स्फुण्टयां बभूव स्फुण्टयां बभूव स्फुण्टयां बभूविव स्फुण्टयां बभूविम। ततः असः अनुप्रयोगः स्फुण्टयामास स्फुण्टयामासतुः स्फुण्टयामासुः स्फुण्टयामासिथ स्फुण्टयामासथुः स्फुण्टयामास स्फुण्टयामास स्फुण्टयामासिव स्फुण्टयामासिम। आत्मनेपदपक्षे स्फुण्टयाञ्चक्रे स्फुण्टयाञ्चक्राते स्फुण्टयाञ्चक्रुरे स्फुण्टयाञ्चक्रुषे स्फुण्टयाञ्चक्राथे स्फुण्टयाञ्चक्रुड्वे स्फुण्टयाञ्चक्रे स्फुण्टयाञ्चक्रुवहे स्फुण्टयाञ्चक्रिमहे। निजभावे पुस्फुण्ट पुस्फुण्टतुः पुस्फुण्टुः पुस्फुण्टिथ पुस्फुण्टथुः पुस्फुण्ट पुस्फुण्ट पुस्फुण्टिव पुस्फुण्टिम। आत्मनेपदपक्षे पुस्फुण्टे पुस्फुण्टिरे पुस्फुण्टे पुस्फुण्टाते पुस्फुण्टिरे पुस्फुण्टिषे पुस्फुण्टाथे पुस्फुण्टिध्वे पुस्फुण्टे पुस्फुण्टिवहे पुस्फुण्टिमहे। लुटि स्फुण्टयिता स्फुण्टयितारौ स्फुण्टयितारः स्फुण्टयितासि स्फुण्टयितास्थः स्फुण्टयितास्थः स्फुण्टयितास्मि स्फुण्टयितास्वः स्फुण्टयितास्मः। ततः आत्मनेपदपक्षे स्फुण्टयिता स्फुण्टयितारौ स्फुण्टयितारः स्फुण्टयितासे स्फुण्टयितासाथे स्फुण्टयिताध्वे स्फुण्टयिताहे स्फुण्टयितास्वहे स्फुण्टयितास्महे। णिजभावपक्षे स्फुण्टिता स्फुण्टितारौ स्फुण्टितारः स्फुण्टितासे स्फुण्टितासाथे स्फुण्टिताध्वे स्फुण्टिताहे स्फुण्टितास्वहे स्फुण्टितास्महे। एवं किल आत्मनेपद स्फुण्ट एवं परस्मैपदपक्षे आत्मनेपदपक्षे च उभयतापि उक्तानि खलु रूपाणि। स्फुण्टिता स्फुण्टितारौ स्फुण्टितारः स्फुण्टितासि स्फुण्टितास्थः स्फुण्टितास्थ स्फुण्टितास्मि स्फुण्टितास्व स्फुण्टितास्मः। आत्मनेपदपक्षे स्फुण्टिता स्फुण्टितारौ स्फुण्टितारः स्फुण्टितासे स्फुण्टितासाथे स्फुण्टिताध्वे स्फुण्टिताहे स्फुण्टितास्वहे स्फुण्टितास्महे। लृटि णिचः पक्षे स्फुण्टिष्यति स्फुण्टिष्यतः स्फुण्टिष्यन्ति स्फुण्टिष्यसि स्फुण्टिष्यथः स्फुण्टिष्यथ स्फुण्टिष्यामि स्फुण्टिष्यावः स्फुण्टिष्यामः स्फुण्टिष्यते स्फुण्टिष्येते स्फुण्टिष्यन्ते स्फुण्टिष्यसे स्फुण्टिष्येथे स्फुण्टिष्यध्वे स्फुण्टिष्ये स्फुण्टिष्यावहे स्फुण्टिष्यामहे। णिजभावपक्षे परस्मैपदे स्फुण्टिष्यति स्फुण्टिष्यतः स्फुण्टिष्यन्ति स्फुण्टिष्यसि स्फुण्टिष्यथः स्फुण्टिष्यथ स्फुण्टिष्यामि स्फुण्टिष्यावः स्फुण्टिष्यामः इति इमानि रूपाणि भवन्ति। ततः अग्रे स्फुण्टिष्यते स्फुण्टिष्येते स्फुण्टिष्यन्ते स्फुण्टिष्यसे स्फुण्टिष्येथे स्फुण्टिष्यध्वे स्फुण्टिष्ये स्फुण्टिष्यावहे स्फुण्टिष्यामहे। लोटि णिचः पक्षे परस्मैपदे स्फुण्टयतु स्फुण्टयतात् स्फुण्टयतां स्फुण्टयन्तु स्फुण्टय स्फुण्टयतात् स्फुण्टयतं स्फुण्टयत स्फुण्टयानि स्फुण्टयाव स्फुण्टयाम। णिजभावपक्षे स्फुण्टत्तु नैव णिचः पक्षे एव आत्मनेपदे स्फुण्टयतां स्फुण्टयेतां स्फुण्टयन्तां स्फुण्टयस्व स्फुण्टयेथां स्फुण्टयध्वं स्फुण्टयै स्फुण्टयावहै स्फुण्टयामहै। णिजभावपक्षे परस्मैपदे स्फुण्टतु स्फुण्टतात् स्फुण्टतां स्फुण्टन्तु स्फुण्टस्फुण्टतात् स्फुण्टतं स्फुण्टत स्फुण्टानि स्फुण्टाव स्फुण्टाम। आत्मनेपदपक्षे
स्फुण्टतां स्फुण्टेतां स्फुण्टन्तां स्फुण्टस्व स्फुण्टेथां स्फुण्टध्वं स्फुण्टै स्फुण्टावहै स्फुण्टामहै। ततः लङि परस्मैपदपक्षे णिचः पक्षे परस्मैपदे अस्फुण्टयत् अस्फुण्टयताम् अस्फुण्टयन् अस्फुण्टयः अस्फुण्टयतम् अस्फुण्टयत अस्फुण्टयम् अस्फुण्टयाव अस्फुण्टयाम। आत्मनेपदपक्षे अस्फुण्टयत अस्फुण्टयेताम् अस्फुण्टयन्त अस्फुण्टयथाः अस्फुण्टयेथाम् अस्फुण्टयध्वम् अस्फुण्टये अस्फुण्टयावहि अस्फुण्टयामहि। आत्मने नैव णिजभावपक्षे परस्मैपदपक्षे अस्फुण्टत् अस्फुण्टताम् अस्फुण्टन् अस्फुण्टः अस्फुण्टतम् अस्फुण्टत अस्फुण्टम् अस्फुण्टाव अस्फुण्टाम। आत्मनेपदपक्षे अस्फुण्टत अस्फुण्टेताम् अस्फुण्टन्त अस्फुण्टथाः अस्फुण्टेथाम् अस्फुण्टध्वम् अस्फुण्टे अस्फुण्टावहि अस्फुण्टामहि। विधिनिङि णिचः पक्षे परस्मैपदे स्फुण्टयेत् स्फुण्टयेतां स्फुण्टयेयुः स्फुण्टयेः स्फुण्टयेतं स्फुण्टयेत स्फुण्टयेयं स्फुण्टयेव स्फुण्टयेम। निजभावपक्षे स्फुण्टेत् स्फुण्टेतां स्फुण्टेयुः नैव आत्मनेपदपक्षे आदौ वदामः। स्फुण्टयेत स्फुण्टयेयातां स्फुण्टयेरन् स्फुण्टयेथाः स्फुण्टयेयाथां स्फुण्टयेध्वं स्फुण्टयेय स्फुण्टयेवहि स्फुण्टयेमहि। तदभावपक्षे स्फुण्टेत् स्फुण्टेतां नाम णिजभावपक्षे स्फुण्टेत् स्फुण्टेतां स्फुण्टेयुः स्फुण्टेः स्फुण्टेतं स्फुण्टेत स्फुण्टेयं स्फुण्टेव स्फुण्टेम। आत्मनेपदपक्षे स्फुण्टेत स्फुण्टेयातां स्फुण्टेरन् स्फुण्टेथाः स्फुण्टेयाथां स्फुण्टेध्वं स्फुण्टेय स्फुण्टेवहि स्फुण्टेमहि। आश्रीलिङि परस्मैपदे स्फुण्ट्यात् स्फुण्ट्यास्तां स्फुण्ट्यासुः स्फुण्ट्याः स्फुण्ट्यास्तं स्फुण्ट्यास्ता स्फुण्ट्यासं स्फुण्ट्यास्व स्फुण्ट्यास्म। आत्मनेपदपक्षे स्फुण्टयीषीष्ट स्फुण्टयीषीयास्तां स्फुण्टयीषीरन् स्फुण्टयीषीष्ठाः स्फुण्टयीषीयास्तां स्फुण्टयीषीध्वं स्फुण्टयीषीय स्फुण्टयीषीवहि स्फुण्टयीषीमहि। सम्यक् इमानि रूपाणि भवन्ति। ततः लुङ्लकारे परस्मैपदे अपुस्फुण्ठत् अपुस्फुण्टत् अपुस्फुण्टताम् अपुस्फुण्टन् अपुस्फुण्टः अपुस्फुण्टतम् अपुस्फुण्टत अपुस्फुण्टम् अपुस्फुण्टाव अपुस्फुण्टाम। एवं खलु। आत्मनेपदपक्षे अपुस्फुण्टत अपुस्फुण्टेताम् अपुस्फुण्टन्त अपुस्फुण्टथाः अपुस्फुण्टेथाम् अपुस्फुण्टध्वम् अपुस्फुण्टे अपुस्फुण्टावहि अपुस्फुण्टामहि। णिचः पक्षे स्फुट् इति अस्ति खलु। अस्फो अस्फो अस्फुन् तत्र यथा स्पदि इत्यादि इदितां रूपाणि उक्तानि तद्वत् तत्रापि स्युः णिचः अभावपक्षे। एवं खलु। अस्फुण्टीत् अस्फुण्टिष्टाम् अस्फुण्टिषुः अस्फुण्टीः अस्फुण्टिष्टम् अस्फुण्टिष्ठ अस्फुण्टिषम् अस्फुण्टिष्व अस्फुण्टिष्म। आत्मनेपदपक्षे चेत् अस्फुण्टिष्ट अस्फुण्टिषाताम् अस्फुण्टिषुः अस्फुण्टिषत अस्फुण्टिष्ठाः अस्फुण्टिषाथाम् अस्फुण्टिध्वम् अस्फुण्टिषि अस्फुण्टिष्वहि अस्फुण्टिष्महि। स्फुटि इत्येतस्य अत्र किञ्चित् मम दोषः जातः तं परिष्कुर्वन्तु इति प्रार्थये। अस्तु। लृङ्लकारे परस्मैपदपक्षे अस्फुण्टिष्यत् तत्रापि णिचः पक्षे अस्फुण्ठिष्यत् अस्फुण्टयिष्यत् अस्फुण्टयिष्यताम् अस्फुण्टयिष्यन् अस्फुण्टयिष्यः अस्फुण्टयिष्यतम् अस्फुण्टयिष्यत अस्फुण्टयिष्यम् अस्फुण्टयिष्याव अस्फुण्टयिष्याम। ततः आत्मनेपदपक्षे अस्फुण्टयिष्यत अस्फुण्टयिष्येताम् अस्फुण्टयिष्यन्त अस्फुण्टयिष्यथाः अस्फुण्टयिष्येथाम् अस्फुण्टयिष्यध्वम् अस्फुण्टयिष्ये अस्फुण्टयिष्यावहि अस्फुण्टयिष्यामहि इति स्फुटि इति पाठभेदेन इमानि रूपाणि भवन्ति। समीचीनम्। इदानीम् अग्रे पश्यामः कः धातुः वर्तते। लक्षदर्शनाङ्कयोः इति। दर्शनाङ्कयोः दर्शनाङ्कनयोः दर्शनार्थे
अङ्कनार्थे च अयं धातुः भवति। एवं खलु, सकर्मकः एव अयं धातुः। अतः अस्य रूपाणि न मूले उक्तानि न च व्याख्यायां, परन्तु अस्माभिः स्वयं वक्तव्यानि। लठि लक्षयति लक्षयतः लक्षयन्ति लक्षयसि लक्षयथः लक्षयथ लक्षयामि लक्षयावः लक्षयामः इति परस्मैपदे। आत्मनेपदे लक्षयते लक्षयेते लक्षयन्ते लक्षयसे लक्षयेथे लक्षयध्वे लक्षये लक्षयावहे लक्षयामहे। लिटि लक्षयाञ्चकार परस्मैपदपक्षे आदौ तत्र लक्षयाञ्चकार लक्षयान् चक्रतुः लक्षयाञ्चक्रुः लक्षयाञ्चकर्थ लक्षयाञ्चक्रतुः लक्षयाञ्चकार लक्षयाञ्चक्र लक्षयाञ्चकार लक्षयाञ्चकर लक्षयाञ्चकृ लक्षयाञ्चकृम। भुवः अनुप्रयोगे लक्षयां बभूव लक्षयां बभूवतुः लक्षयां बभूवुः लक्षयां बभूविथ लक्षयां बभूवथुः लक्षयां बभूव लक्षयां बभूव लक्षयां बभूविव लक्षयां बभूविम। असः अनुप्रयोगे लक्षयामास लक्षयामासतुः लक्षयामासुः लक्षयामासिथ लक्षयामासथुः लक्षयामास लक्षयामास लक्षयामासिव लक्षयामासिम। ततः अग्रे भवति आत्मनेपदपक्षे क्रियः एव अनुप्रयोगे सति भवति। लक्षयाञ्चक्रे लक्षयाञ्चक्राते लक्षयाञ्चक्रिरे लक्षयाञ्चकृषे लक्षयाञ्चक्राते लक्षयाञ्चकृभ्रे लक्षयाञ्चक्रे लक्षयाञ्चकृभे लक्षयाञ्चकृमहे इति इमानि रूपाणि भवन्ति। ततः अग्रे लुट् लकारः भवति परस्मैपदे लक्षयिता लक्षयितारौ लक्षयितारः लक्षयितासि लक्षयितास्थः लक्षयितास्थ लक्षयितास्मि लक्षयितास्वः लक्षयितास्मः। आत्मनेपदपक्षे लक्षयिता लक्षयितारौ लक्षयितारः लक्षयितासे लक्षयितासाथे लक्षयिताध्वे लक्षयिताहे लक्षयितास्वहे लक्षयितास्महे। ततः लृट् लकारे परस्मैपदे लक्षयिष्यति लक्षयिष्यतः लक्षयिष्यन्ति लक्षयिष्यसि लक्षयिष्यत्थः लक्षयिष्यथ लक्षयिष्यामि लक्षयिष्यावः लक्षयिष्यामः। आत्मनेपदपक्षे लक्षयिष्यते लक्षयिष्येते लक्षयिष्यन्ते लक्षयिष्यसे लक्षयिष्येथे लक्षयिष्यध्वे लक्षयिष्ये लक्षयिष्यावहे लक्षयिष्यामहे। लोटि परस्मैपदपक्षे लक्षयतु लक्षयतात लक्षयतां लक्षयन्तु लक्षय लक्षयतात लक्षयतं लक्षयत लक्षयाणि लक्षयाव लक्षयाम। आत्मनेपदपक्षे लक्षयतां लक्षयेतां लक्षयन्तां लक्षयस्व लक्षयेथां लक्षयध्वं लक्षयै लक्षयावहै लक्षयामहै। लङि परस्मैपदपक्षे अलक्षयत् अलक्षयताम् अलक्षयन् अलक्षयः अलक्षयतम् अलक्षयत अलक्षयम् अलक्षयाव अलक्षयाम। आत्मनेपदपक्षे अलक्षयत अलक्षयेताम् अलक्षयन्त अलक्षयथाः अलक्षयेथाम् अलक्षयध्वम् अलक्षये अलक्षयावहि अलक्षयामहि। विधिलिङि लक्षयेत् लक्षयेताम् लक्षयेयुः लक्षयेः लक्षयेतं लक्षयेत लक्षयेयं लक्षयेव लक्षयेम। आत्मनेपदपक्षे लक्षयेत लक्षयेयातां लक्षयेरन् लक्षयेथाः लक्षयेयाथां लक्षयेध्वं लक्षयेय लक्षयेवहि लक्षयेमहि। ततः आशीर्लिङि आत्मनेपदे नैव परस्मैपदपक्षे लक्ष्यात् लक्ष्यास्तां लक्ष्यासुः लक्ष्याः लक्ष्यास्तं लक्ष्यास्थ लक्ष्यासं लक्ष्यास्व लक्ष्यास्म। आत्मनेपदपक्षे लक्षयिषीष्ट लक्षयिषीयास्तां लक्षयिषीरन् लक्षयिषीष्ठाः लक्षयिषीयास्तां लक्षयिषीढ्वं लक्षयिषीय लक्षयिषीवहि लक्षयिषीमहि। लुङि परस्मैपदपक्षे अललक्षत नैव तत्र अललक्षत् अललक्षत् अललक्षताम् अललक्षन् अललक्षः अललक्षतम् अललक्षत अललक्षम् अललक्षाव अललक्षाम। आत्मनेपदपक्षे अललक्षत अललक्षेताम् अललक्षन्त अललक्षथाः अललक्षेताम् अललक्षध्वम्
अलक्षे अललक्षावहि अललक्षामहि लृङि परस्मैपदपक्षे अलक्षयिष्यत् अलक्षयिष्येताम् अलक्षयिष्यताम् अलक्षयिष्यन् अलक्षयिष्यः अलक्षयिष्यत्तम् अलक्षयिष्यत अलक्षयिष्यम् अलक्षयिष्याव अलक्षयिष्याम आत्मनेपदपक्षे अलक्षयिष्यत अलक्षयिष्येताम् अलक्षयिष्यन्त अलक्षयिष्यथाः अलक्षयिष्येथाम् अलक्षयिष्यध्वम् अलक्षयिष्ये अलक्षयिष्यावहि अलक्षयिष्यामहि इति लृङि आत्मनेपदपक्षे रूपाणि भवन्ति। समीचीनं। ततः अग्रे धातुः दृश्यते कुद्रि अनृतभाषणे कुन्द्रयति इति एकं रूपं दत्तं वर्तते। सम्यक् वदामः अस्यापि रूपाणि। लटि परस्मैपदपक्षे आदौ कुन्द्रयति कुन्द्रयतः कुन्द्रयन्ति कुन्द्रयसि कुन्द्रयथः कुन्द्रयथ कुन्द्रयामि कुन्द्रयावः कुन्द्रयामः आत्मनेपदपक्षे कुन्द्रयते कुन्द्रयेते कुन्द्रयन्ते कुन्द्रयसे कुन्द्रयेथे कुन्द्रयध्वे कुन्द्रये कुन्द्रयावहे कुन्द्रयामहे एवं खलु। अत्र णिचः अभावपक्षे यतोहि ईदितां विषये सर्वत्रापि तथा चिन्तनीयम् इति ग्रन्थकारेण उक्तमस्ति खलु, अतः तथैव गच्छामः। णिचः अभावपक्षे कृन्द्रति नैव कुन्द्रति कुन्द्रतः कुन्द्रन्ति कुन्द्रसि कुन्द्रथः कुन्द्रथ कुन्द्रामि कुन्द्रावः कुन्द्रामः खलु। ततः आत्मनेपदपक्षे कुन्द्रते कुन्द्रेते कुन्द्रन्ते कुन्द्रसे कुन्द्रेथे कुन्द्रध्वे कुन्द्रे कुन्द्रावहे कुन्द्रामहे। लिटि परस्मैपदपक्षे कुन्द्रयान् चकार कुन्द्रयान् चक्रतुः कुन्द्रयान् चक्रुः कुन्द्रयान् चकर्थ कुन्द्रयान् चक्रथुः कुन्द्रयान् चक्र कुन्द्रयान् चकार कुन्द्रयान् चकर कुन्द्रयान् चक्रुव कुन्द्रयान् चक्रुम एवं खलु। भुवः अनुप्रयोग कुन्द्रयां बभूव कुन्द्रयां बभूव तुः कुन्द्रयां बभूवुः कुन्द्रयां बभूविथ कुन्द्रयां बभूवत्थुः कुन्द्रयां बभूव कुन्द्रयां बभूव कुन्द्रयां बभूविव कुन्द्रयां बभूविम एवं खलु। असः अनुप्रयोगे कुन्द्रयामास कुन्द्रयामासतुः कुन्द्रयामासुः कुन्द्रयामास नैव कुन्द्रयामासिथ कुन्द्रयामासथुः कुन्द्रयामास कुन्द्रयामास कुन्द्रयामासिव कुन्द्रयामासिम इति भवन्ति। आत्मनेपदपक्षे च कथं कुन्द्रयान् चक्रे कुन्द्रयान् चक्राते कुन्द्रयान् चक्रुरे चक्रिरे कुन्द्रयान् चक्राथे कुन्द्रयान् नैव कुन्द्रयान् चक्रुषे कुन्द्रयान् चक्राथे कुन्द्रयान् चक्रिड्वे कुन्द्रयान् चक्रे कुन्द्रयान् चक्रुवहे कुन्द्रयान् चक्रुमहे इति इमानि रूपाणि भवन्ति। णिचः अभावपक्षे कुन्द्र इति अस्ति खलु चुकुन्द्र एवं खलु। चुकुन्द्र चुकुन्द्रतुः चुकुन्द्रुः चुकुन्द्रिथ चुकुन्द्रथुः चुकुन्द्रथ एवं चुकुन्द्र चुकुन्द्र चुकुन्द्रिव चुकुन्द्रिम। आत्मनेपदपक्षे चुकुन्द्रे चुकुन्द्राते चुकुन्द्रिरे चुकुन्द्रिषे चुकुन्द्राथे चुकुन्द्रिद्धे चुकुन्द्रिषे चुकुन्द्रे चुकुन्द्रिवहे चुकुन्द्रिमहे एवं खलु। लुटि परस्मैपदपक्षे तत्रापि णिचः पक्षे कुन्द्रयिता कुन्द्रयितारौ कुन्द्रयितारः कुन्द्रयितासि कुन्द्रयितास्थः कुन्द्रयितास्था कुन्द्रयितास्मि कुन्द्रयितास्वः कुन्द्रयितास्मः। लुटि नैव तदेव लुटि आत्मनेपदपक्षे कुन्द्रयिता कुन्द्रयितारौ कुन्द्रयितारः कुन्द्रयितासे कुन्द्रयितासाथे कुन्द्रयिताध्वे कुन्द्रयिताहे कुन्द्रयितास्वहे कुन्द्रयितास्महे। ततः आम्
णिचः अभावपक्षे कुन्द्रिता कुन्द्रितारौ कुन्द्रितारः कुन्द्रितासि कुन्द्रितास्थः कुन्द्रितास्था कुन्द्रितास्मि कुन्द्रितास्वः कुन्द्रितास्मः। ततः आत्मनेपदपक्षे कुन्द्रिता कुन्द्रितारौ कुन्द्रितारः कुन्द्रितासे कुन्द्रितासाथे कुन्द्रिताध्वे कुन्द्रिताहे कुन्द्रितास्वहे कुन्द्रितास्महे। ततः लृटि शनः पक्षे परस्मैपदे कुन्द्रयिष्यति कुन्द्रयिष्यतः कुन्द्रयिष्यन्ति कुन्द्रयिष्यसि कुन्द्रयिष्यथः कुन्द्रयिष्यथ कुन्द्रयिष्यामि कुन्द्रयिष्यावः कुन्द्रयिष्यामः। एवं खलु। ततः आत्मनेपदपक्षे कुन्द्रयिष्यते कुन्द्रयिष्येते कुन्द्रयिष्यन्ते कुन्द्रयिष्यसे कुन्द्रयिष्येथे कुन्द्रयिष्यध्वे कुन्द्रयिष्ये कुन्द्रयिष्यावहे कुन्द्रयिष्यामहे। समीचीनं। ततः णिचः अभावपक्षे कुन्द्रिष्यति कुन्द्रिष्यतः कुन्द्रिष्यन्ति कुन्द्रिष्यसि कुन्द्रिष्यत्थः कुन्द्रिष्यथ कुन्द्रिष्यामि कुन्द्रिष्यावः कुन्द्रिष्यामः। आत्मनेपदपक्षे कुन्द्रिष्यते कुन्द्रिष्येते कुन्द्रिष्यन्ते कुन्द्रिष्यसे कुन्द्रिष्येथे कुन्द्रिष्यध्वे कुन्द्रिष्ये कुन्द्रिष्यावहे कुन्द्रिष्यामहे। एवं किल। लोटि णिचः पक्षे परस्मैपदे कुन्द्रयतु कुन्द्रयतात् कुन्द्रयतां कुन्द्रयन्तु कुन्द्रय कुन्द्रयतात् कुन्द्रयतं कुन्द्रयत कुन्द्रयाणि। एवं खलु। कुन्द्रयाणि कुन्द्रयाणि कुन्द्रयाव कुन्द्रयाम। आत्मनेपदपक्षे कुन्द्रयतां कुन्द्रयेतां कुन्द्रयन्तां कुन्द्रयस्व कुन्द्रयेथां कुन्द्रयध्वं कुन्द्रयै कुन्द्रयावहै कुन्द्रयामहै। णिचः अभावपक्षे परस्मैपदे कुन्द्रतु कुन्द्रतात् कुन्द्रतां कुन्द्रन्तु कुन्द्रकुन्द्रतात् कुन्द्रतं कुन्द्रत कुन्द्राणि कुन्द्राव कुन्द्राम। आत्मनेपदपक्षे कुन्द्रयतां कुन्द्रयेतां कुन्द्रयन्तां कुन्द्रयस्व कुन्द्रयेथां कुन्द्रयध्वं कुन्द्रयै कुन्द्रयावहै कुन्द्रयामहै। ततः लङि परस्मैपदपक्षे णिचि अकुन्द्रयत् कुन्द्र इति अस्ति खलु कुद्रि इति खलु धातुः। अकुन्द्रयत् अकुन्द्रयताम् अकुन्द्रयन् अकुन्द्रयः अकुन्द्रयतम् अकुन्द्रयत अकुन्द्रयम् अकुन्द्रयाव अकुन्द्रयाम। आत्मनेपदपक्षे अकुन्द्रयत अकुन्द्रयेताम् अकुन्द्रयन्त अकुन्द्रयथाः अकुन्द्रयेथाम् अकुन्द्रयध्वम् अकुन्द्रये अकुन्द्रयावहि अकुन्द्रयामहि। एवं खलु। णिचः अभावपक्षे परस्मैपदे अकृन्दत् अकुन्द्रत् अकुन्द्रताम् अकुन्द्रन् अकुन्द्रः अकुन्द्रतम् अकुन्द्रत अकुन्द्रम् अकुन्द्राव अकुन्द्राम। आत्मनेपदपक्षे अकुन्द्रत अकुन्द्रेताम् अकुन्द्रन्त अकुन्द्रथाः अकुन्द्रेथाम् अकुन्द्रध्वम् अकुन्द्रे अकुन्द्रावहि अकुन्द्रामहि। ततः विधिलिङि णिचः पक्षे परस्मैपदे कुन्द्रयेत् कुन्द्रयेतां कुन्द्रयेयुः कुन्द्रयेः कुन्द्रयेतं कुन्द्रयेत कुन्द्रयेयं कुन्द्रेयं नैव कुन्द्रयेयं कुन्द्रयेव कुन्द्रयेम। आत्मनेपदपक्षे कुन्द्रयेत कुन्द्रयेयातां कुन्द्रयेरन् कुन्द्रयेथाः कुन्द्रयेयाथां कुन्द्रयेध्वं कुन्द्रयेय कुन्द्रयेवहि कुन्द्रयेमहि। णिचः अभावपक्षे परस्मैपदे कुन्द्रेत् कुन्द्रेतां कुन्द्रेयुः कुन्द्रेः कुन्द्रेतं कुन्द्रेत कुन्द्रेयं कुन्द्रेव कुन्द्रेम। आत्मनेपदपक्षे कुन्द्रेत कुन्द्रेयातां कुन्द्रेरन् कुन्द्रेथाः कुन्द्रेयाथां कुन्द्रेध्वं कुन्द्रेय कुन्द्रेवहि कुन्द्रेमहि। आशीर्लिङि परस्मैपदे एकविधमेव रूपं सर्वात्मना कुन्द्रयात् कुन्द्रयास्तां कुन्द्रयासुः कुन्द्रयाः कुन्द्रयास्तं कुन्द्रयास्त कुन्द्रयासं कुन्द्रयास्व कुन्द्रयास्म। आत्मनेपदपक्षे कुन्द्रयीषीष्ठ कुन्द्रयीषीयास्तां कुन्द्रयीषीरन् कुन्द्रयीषीष्ठाः कुन्द्रयीषीयास्तां कुन्द्रयीषीढ्वं कुन्द्रयीषीय कुन्द्रयीषीवहि कुन्द्रयीषीमहि। कुन्द्रयीषीय कुन्द्रयीषीवहि कुन्द्रयीषीमहि। खलु।
णिचः अभावपक्षेपि वस्तुतः आश्लिङ्गिरूपाणि वक्तव्यानि। तथा चेत् कुन्द्रीशीष्ट कुन्द्रीशीयास्तां कुन्द्रीशीरन्, कुन्द्रीशीष्ठाः कुन्द्रीशीयास्तां कुन्द्रीशीढ्वं कुन्द्रीशीय कुन्द्रीशीवहि कुन्द्रीशीमहि इत्येवं रीत्या रूपाणि भविष्यन्ति। लृङ्लकारे परस्मैपदे णिचः पक्षे अचुकुन्द्रत् अचुकुन्द्रताम् अचुकुन्द्रन्, अचुकुन्द्रः अचुकुन्द्रतम् अचुकुन्द्रता, अचुकुन्द्रम् अचुकुन्द्राव अचुकुन्द्रा। आत्मनेपदपक्षे अचुकुन्द्रता अचुकुन्द्रेताम् अचुकुन्द्रन्ता, अचुकुन्द्रथाः अचुकुन्द्रेथाम् अचुकुन्द्रध्वम् अचुकुन्द्रे, अचुकुन्द्रे अचुकुन्द्रावहि अचुकुन्द्रामहि। णिचः अभावपक्षे परस्मैपदे अचो नैव, तत्र कुन्द् इति अस्ति खलु, अकुन्दीत् अकुन्दिष्टाम् अकुन्दिषुः अकुन्दीः अकुन्दिष्टम् अकुन्दिष्ट अकुन्दिषम् अकुन्दिष्व अकुन्दिष्म। आत्मनेपदपक्षे अकुन्दिष्टा अकुन्दिषाताम् अकुन्दिषत अकुन्दिष्ठाः अकुन्दिषाथाम् अकुन्दिढ्वम् अकुन्दिषि अकुन्दिष्वहि अकुन्दिष्महि। लृङ्लकारे परस्मैपदपक्षे णिचः पक्षे अकुन्द्रयिष्यत् अकुन्द्रयिष्यन् अकुन्द्रयिष्यताम् अकुन्द्रयिष्यन् अकुन्द्रयिष्यः अकुन्द्रयिष्यतम् अकुन्द्रयिष्यत अकुन्द्रयिष्यम् अकुन्द्रयिष्याव अकुन्द्रयिष्याम। आत्मनेपदपक्षे अकुन्द्रयिष्यता अकुन्द्रयिष्येताम् अकुन्द्रयिष्यन्त अकुन्द्रयिष्यथाः अकुन्द्रयिष्येथाम् अकुन्द्रयिष्यध्वम् अकुन्द्रयिष्ये अकुन्द्रयिष्यावहि अकुन्द्रयिष्यामहि। णिचः अभावपक्षे परस्मैपदे अकुन्द्रिष्यत् अकुन्द्रिष्यताम् अकुन्द्रिष्यन् अकुन्द्रिष्यः अकुन्द्रिष्यतम् अकुन्द्रिष्यत अकुन्द्रिष्यम् अकुन्द्रिष्याव अकुन्द्रिष्याम। आत्मनेपदपक्षे अकुन्द्रिष्यत नैव अकुन्द्रिष्यत सत्यम् अकुन्द्रिष्यत अकुन्द्रिष्यताम् अकुन्द्रिष्यताम् अकुन्द्रिष्यन् अकुन्द्रिष्यः अकुन्द्रिष्यतम् अकुन्द्रिष्यत अकुन्द्रिष्यम् अकुन्द्रिष्याव अकुन्द्रिष्याम। आत्मनेपदे अकुन्द्रिष्यत अकुन्द्रिष्येताम् अकुन्द्रिष्यन्त अकुन्द्रिष्यथाः अकुन्द्रिष्येथाम् अकुन्द्रिष्यध्वम् अकुन्द्रिष्ये अकुन्द्रिष्यावहि अकुन्द्रिष्यामहि इति सर्वाणि अपि रूपाणि कृदि इति धातोः विषये भवन्ति। कृदि अनृतभाषणे इति च धातुः अस्माभिः पठितः एव। लड उपसेवायाम् इति अस्ति अग्रिमः धातुः। तस्य एकं रूपं मूले दत्तं दृश्यते लाडयति। तत्र व्याख्याता कथयति णिचि अत उपधा वृद्धिः एवमग्रेपि ज्ञेयम्। ततः लुङः अपि एकं रूपं दत्तवान् अलीलडत्। अस्तु, लटि वदामः परस्मैपदपक्षे। तत्र आम् लाडयति लाडयतः लाडयन्ति लाडयसि लाडयथः लाडयथः लाडयामि लाडयावः लाडयामः। ततः आत्मनेपदपक्षे लाडयते एवं लाडयते लाडयेते लाडयन्ते लाडयसे लाडयेथे लाडयद्धे लाडये लाडयावहे लाडयामहे। लिटि परस्मैपदपक्षे लाडयाञ्चकार लाडयाञ्चक्रतुः लाडयाञ्चक्रुः चकर्थ लाडयाञ्चक्रतुः लाडयाञ्चक्र लाडयाञ्चकार लाडयाञ्चकृव लाडयाञ्चकृम। ततः भुवः अनुप्रयोगे लाडयां बभूव लाडयां बभूवतुः लाडयां बभूवुः लाडयां बभूविथ लाडयां बभूवथुः लाडयां बभूव लाडयां बभूव लाडयां बभूविव लाडयां बभूविम। ततः आम् असः अनुप्रयोगे लाडयामास लाडयामासतुः लाडयामासुः लाडयामासिथ लाडयामासत्थुः लाडयामास लाडयामास लाडयामासिव लाडयामासिम। एवं खलु। तदनन्तरं एवं क्रियः अनुप्रयोगे आत्मनेपदपक्षे लाडयाञ्चक्रे लाडयाञ्चक्रारे लाडयाञ्चक्रिरे लाडयाञ्चकृषे लाडयाञ्चक्राथे लाडयाञ्चक्रिढे लाडयाञ्चक्रे
तदनन्तरं लुट् लकारः भवति अग्रे। तस्य परस्मैपदपक्षे लाडयिता लाडयितारौ लाडयितारः लाडयितासि लाडयितास्थः लाडयितास्था लाडयितास्मि लाडयितास्वः लाडयितास्मः। आत्मनेपदपक्षे लाडयिता लाडयितारौ लाडयितारः लाडयितासे लाडयितासाथे लाडयिताध्वे लाडयिताहे लाडयितास्वहे लाडयितास्महे। ततः लृटि परस्मैपदपक्षे लाडयिष्यति लाडयिष्यतः लाडयिष्यन्ति लाडयिष्यसि लाडयिष्यत्थः लाडयिष्यथः लाडयिष्यामि लाडयिष्यावः लाडयिष्यामः। आत्मनेपदपक्षे लाडयिष्यते लाडयिष्येते लाडयिष्यन्ते लाडयिष्यसे लाडयिष्येथे लाडयिष्यध्वे लाडयिष्ये लाडयिष्यावहे लाडयिष्यामहे। लोटि परस्मैपदपक्षे लाडयतु लाडयतात् लाडयतां लाडयन्तु लाडय लाडयतात् लाडयतं लाडयत लाडयानि लाडयाव लाडयाम। आत्मनेपदपक्षे लाडयतां लाडयेतां लाडयन्तां लाडयस्व लाडयेथां लाडयध्वं लाडयै लाडयावहै लाडयामहै। लङि परस्मैपदपक्षे अलाडयत् अलाडयताम् अलाडयन् अलाडयः अलाडयत्तम् अलाडयत अलाडयम् अलाडयाव अलाडयाम। आत्मनेपदपक्षे अलाडयत अलाडयेताम् अलाडयन्त अलाडयथाः अलाडयेथाम् अलाडयध्वम् अलाडये अलाडयावहि अलाडयामहि। विधिलिङि परस्मैपदपक्षे लाडयेत् लाडयेयातां लाडयेत् लाडयेतां लाडयेयुः लाडयेः लाडयेतं लाडयेत लाडयेयं लाडयेव लाडयेम। आत्मनेपदपक्षे लाडयेत लाडयेयातां लाडयेरन् लाडयेथाः लाडयेयाथां लाडयेध्वं लाडयेय लाडयेवहि लाडयेमहि। आशीर्लिङि परस्मैपदपक्षे लाड्यात् लाड्यास्तां लाड्यासुः लाड्याः लाड्यास्तं लाड्यास्थ लाड्यासं लाड्यास्व लाड्यास्म। आत्मनेपदपक्षे लाडयिषीष्ट लाडयिषीयास्तां लाडयिषीरन् लाडयिषीष्ठाः लाडयिषीयास्थां लाडयिषीध्वं लाडयिषीय लाडयिषीवहि लाडयिषीमहि। ततः लुङि परस्मैपदपक्षे व्याख्यात्रा एकं रूपं दत्तमस्ति अलीलडत् अलीलडत् अलीलडताम् अलीलडन् अलीलडः अलीलडतम् अलीलडत अलीलडम् अलीलडाव अलीलडाम। आत्मनेपदपक्षे अलीलडत अलीलडेताम् अलीलडन्त अलीलडथाः अलीलडेथाम् अलीलडध्वम् अलीलडे अलीलडावहि अलीलडामहि। लृङि परस्मैपदपक्षे अलाडयिष्यत् अलाडयिष्यताम् अलाडयिष्यन् अलाडयिष्यः अलाडयिष्यतम् अलाडयिष्यत अलाडयिष्यम् अलाडयिष्याव अलाडयिष्याम। आत्मनेपदपक्षे अलाडयिष्यत अलाडयिष्येताम् अलाडयिष्यन्त अलाडयिष्यथाः अलाडयिष्येथाम् अलाडयिष्यध्वम् अलाडयिष्ये अलाडयिष्यावहि अलाडयिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रिमः धातुः द्रष्टव्यः। लड इति धातोः अनन्तरं मूले भवति धातुः मिदि स्नेहने इदित् अस्ति। अतः मिन्दयति इति णिजपक्षे मिन्दति इति णिजभावपक्षे। अस्तु, अन्यानि सर्वाणि रूपाणि वदामः। तत्र आम् लटि परस्मैपदपक्षे णिचः च पक्षे मिन्दयति मिन्दयतः मिन्दयन्ति मिन्दयसि मिन्दयत्थः मिन्दयथ मिन्दयामि मिन्दयावः मिन्दयामः। आत्मनेपदपक्षे मिन्दयते मिन्दयेते मिन्दयन्ते मिन्दयसे मिन्दयेथे मिन्दयध्वे मिन्दये मिन्दयावहे मिन्दयामहे। णिजभावपक्षे लटि मिन्दति मिन्दतः मिन्दन्ति मिन्दसि मिन्दत्थः मिन्दथ मिन्दामि मिन्दावः मिन्दामः। आत्मनेपदपक्षे मिन्दते मिन्देते मिन्दन्ते मिन्दसे मिन्देथे मिन्दध्वे मिन्दे मिन्दावहे मिन्दामहे। लिटि परस्मैपदपक्षे मिन्दयाञ्चकार मिन्दयाञ्चक्रतुः मिन्दयाञ्चक्रुः मिन्दयाञ्चकर्थ मिन्दयाञ्चक्रतुः मिन्दयाञ्चक्र
मिन्दयान् चकार मिन्दयान् चकरमिन्दयान् चकृवमिन्दयान् चकृम। सम्यक्। भुवः अनुप्रयोग मिन्दयां भुव मिन्दयां बभूवतुः मिन्दयां बभूवुः मिन्दयां बभूविथ मिन्दयां बभूवत्थुः मिन्दयां बभूव मिन्दयां बभूव मिन्दयां बभूविव मिन्दयां बभूविम। ततः आम् असः अनुप्रयोगः मिन्दयामास मिन्दयामासतुः मिन्दयामासुः मिन्दयामासिथ मिन्दयामासथुः मिन्दयामास मिन्दयामासः मिन्दयामासिव मिन्दयामासिम। आत्मनेपदपक्षे मिन्दयान् चक्रे मिन्दयान् चक्राते मिन्दयान् चक्रुरे मिन्दयान् चक्रुषे मिन्दयान् चक्राथे मिन्दयान् चक्रुड्वे मिन्दयान् चक्रे मिन्दयान् चक्रुवहे मिन्दयान् चक्रुमहे इति इमानि रूपाणि भवन्ति। ततः लुटि परस्मैपदपक्षे नैव लिटि एव णिचः अभावपक्षे मिमिन्द मिमिन्दतुः मिमिन्दुः मिमिन्द मिमिन्दिथ मिमिन्दथुः मिमिन्द मिमिन्द मिमिन्दिव मिमिन्दिम। आत्मनेपदपक्षे मिमिन्दे मिमिन्दाते मिमिन्दिरे मिमिन्दिषे मिमिन्दाथे मिमिन्दिध्वे मिमिन्दे मिमिन्दिवहे मिमिन्दिमहे। इदानीं लुट्लकारः तत्रापि णिचः पक्षे परस्मैपदे मिन्दयिता मिन्दयितारौ मिन्दयितारः मिन्दयितासि मिन्दयितास्थः मिन्दयितास्थ मिन्दयितास्मि मिन्दयितास्वः मिन्दयितास्मः। आत्मनेपदपक्षे मिन्दयिता मिन्दयितारौ मिन्दयितारः मिन्दयितासे मिन्दयितासाथे मिन्दयिताध्वे मिन्दयिताहे मिन्दयितास्वहे मिन्दयितास्महे। तदनन्तरं णिजभावपक्षे परस्मैपदे लुटि मिन्दिता मिन्दितारो मिन्दितारः मिन्दितासि मिन्दितास्थः मिन्दितास्थ मिन्दितास्मि मिन्दितास्वः मिन्दितास्मः। आत्मनेपदपक्षे मिन्दिता मिन्दितारो मिन्दितारः मिन्दितासे मिन्दितासाथे मिन्दिताध्वे मिन्दिताहे मिन्दितास्वहे मिन्दितास्महे। ततः लृटि परस्मैपदपक्षे मिन्दयिष्यति मिन्दयिष्यतः मिन्दयिष्यन्ति मिन्दयिष्यसि मिन्दयिष्यथः मिन्दयिष्यथ मिन्दयिष्यामि मिन्दयिष्यावः मिन्दयिष्यामः। आत्मनेपदपक्षे मिन्दयिष्यते मिन्दयिष्येते मिन्दयिष्यन्ते मिन्दयिष्यसे मिन्दयिष्येथे मिन्दयिष्यध्वे मिन्दयिष्ये मिन्दयिष्यावहे मिन्दयिष्यामहे। ततः णिजभावपक्षे परस्मैपदे लृटि मिन्दिष्यति मिन्दिष्यतः मिन्दिष्यन्ति मिन्दिष्यसि मिन्दिष्यत्थः मिन्दिष्यथ मिन्दिष्यामि मिन्दिष्यावः मिन्दिष्यामः। आत्मनेपदपक्षे मिन्दिष्यते मिन्दिष्येते मिन्दिष्यन्ते मिन्दिष्यसे मिन्दिष्येथे मिन्दिष्यध्वे मिन्दिष्ये मिन्दिष्यावहे मिन्दिष्यामहे। लोटि परस्मैपदपक्षे णिचि मिन्दयतु मिन्दयतात् मिन्दयतां मिन्दयन्तु मिन्दय मिन्दयतात् मिन्दयतं मिन्दयत मिन्दयानि मिन्दयाव मिन्दयाम। आत्मनेपदपक्षे मिन्दयतां मिन्दयेतां मिन्दयन्तां मिन्दयस्व मिन्दयेथां मिन्दयध्वं मिन्दयै मिन्दयावहै मिन्दयामहै। णिजभावपक्षे परस्मैपदे लोटि मिन्दतु मिन्दतात् मिन्दतां मिन्दन्तु मिन्दतात् मिन्दतं मिन्दत मिन्दानि मिन्दाव मिन्दाम। आत्मनेपदपक्षे मिन्दतां मिन्देतां मिन्दन्तां मिन्दस्व मिन्देथां मिन्दध्वं मिन्दयि मिन्दावहै मिन्दामहै। लङि परस्मैपदपक्षे अमिन्दयत् तत्रापि णिचः पक्षे अमिन्दयत् अमिन्दयताम् अमिन्दयन् अमिन्दयः अमिन्दयत्तम् अमिन्दयत अमिन्दयम् अमिन्दयाव अमिन्दयाम। आत्मनेपदपक्षे अमिन्दयत अमिन्दयेताम् अमिन्दयन्त अमिन्दयथाः अमिन्दयेथाम् अमिन्दयध्वम् अमिन्दये अमिन्दयावहि अमिन्दयामहि। समीचीनम्। णिचः अभावपक्षे परस्मैपदे लङि अमिन्दत् अमिन्दताम् अमिन्दन् अमिन्दः अमिन्दतम् अमिन्दत अमिन्दम् अमिन्दाव अमिन्दाम। आत्मनेपदपक्षे
अमिन्दत अमिन्देताम् अमिन्दन्त अमिन्दथाः अमिन्देथाम् अमिन्दध्वम् अमिन्दे अमिन्दावहि अमिन्दामहि। विधिलिङ्गि परस्मैपदपक्षे णिचि मिन्दयेत् मिन्दयेतां मिन्दयेयुः मिन्दयेः मिन्दयेतं मिन्दयेत मिन्दयेयं मिन्दयेव मिन्दयेम। आत्मनेपदपक्षे मिन्दयेत मिन्दयेयातां मिन्दयेरन् मिन्दयेथाः मिन्दयेयाथां मिन्दयेध्वं मिन्दयेय मिन्दयेवहि मिन्दयेमहि। णिचः अभावपक्षे मिन्देत् मिन्देतां मिन्देयुः मिन्देः मिन्देतं मिन्देत मिन्देयं मिन्देव मिन्देम। आत्मनेपदपक्षे मिन्देत मिन्देयातां मिन्देरन् मिन्देथाः मिन्देयाथां मिन्देध्वं मिन्देय मिन्देवहि मिन्देमहि। ततः आशीर्लिङ्गि परस्मैपदपक्षे मिन्द्यात् मिन्द्यास्तां मिन्द्यासुः मिन्द्याः मिन्द्यास्तं मिन्द्यास्तं मिन्द्यासं मिन्द्यास्व मिन्द्यास्म। आत्मनेपदपक्षे मिन्दयीषीष्ट मिन्दयीषीयास्तां मिन्दयीषीरन् मिन्दयीषीष्ठाः मिन्दयीषीयास्थां मिन्दयीषीढ्वं मिन्दयीषीय मिन्दयीषीवहि मिन्दयीषीमहि। आत्मनेपदे तत्र णिचः अभावपक्षे मिन्दीषीष्ट मिन्दीषीयास्तां मिन्दीषीरन् मिन्दीषीष्ठाः मिन्दीषीयास्थां मिन्दीषीढ्वं मिन्दीषीय मिन्दीषीवहि मिन्दीषीमहि। लुङि परस्मैपदपक्षे णिचः पक्षे अमिमिन्दत् अमिमिन्दताम् अमिमिन्दन् अमिमिन्दः अमिमिन्दतम् अमिमिन्दत अमिमिन्दम् अमिमिन्दाव अमिमिन्दाम। आत्मनेपदपक्षे अमिमिन्दत अमिमिन्देताम् अमिमिन्दन्त अमिमिन्दथाः अमिमिन्देथाम् अमिमिन्दध्वम् अमिमिन्दे अमिमिन्दावहि अमिमिन्दामहि। णिचः अभावपक्षे लुङि अमिन्दत् अमिन्दीत् अमिन्दिष्टाम् अमिन्दिषुः अमिन्दीः अमिन्दिष्टम् अमिन्दिष्ट अमिन्दिषम् अमिन्दिष्व अमिन्दिष्म। आत्मनेपदपक्षे अमिन्दिष्ट अमिन्दिषाताम् अमिन्दिषत अमिन्दिष्ठाः अमिन्दिषाथाम् अमिन्दिढ्वम् अमिन्दिषि अमिन्दिष्वहि अमिन्दिष्महि। लृङि परस्मैपदपक्षे णिचि अमिन्दयिष्यत् अमिन्दयिष्यताम् अमिन्दयिष्यन् अमिन्दयिष्यः अमिन्दयिष्यतम् अमिन्दयिष्यत अमिन्दयिष्यम् अमिन्दयिष्याव अमिन्दयिष्याम। आत्मनेपदपक्षे अमिन्दयिष्यत् अमिन्दयिष्यत अमिन्दयिष्येताम् अमिन्दयिष्यन्त अमिन्दयिष्यथाः अमिन्दयिष्येथाम् अमिन्दयिष्यध्वम् अमिन्दयिष्ये अमिन्दयिष्यावहि अमिन्दयिष्यामहि। परस्मै नाम णिचः अभावपक्षे परस्मैपदे अमिन्दिष्यत् अमिन्दिष्यताम् अमिन्दिष्यन् अमिन्दिष्यः अमिन्दिष्यतम् अमिन्दिष्यत अमिन्दिष्यम् अमिन्दिष्याव अमिन्दिष्याम। आत्मनेपदपक्षे अमिन्दिष्यत अमिन्दिष्येताम् अमिन्दिष्यन्त अमिन्दिष्यथाः अमिन्दिष्येथाम् अमिन्दिष्यध्वम् अमिन्दिष्ये अमिन्दिष्यावहि अमिन्दिष्यामहि इति इमानि रूपाणि भवन्ति। अद्यतनपाठे तावत् एतावानेव विचारः भवतु। अग्रिमे पाठे वयं पुनः अग्रिमं धातुमादाय उपस्थिताः भवामः। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहृदिवन्तोऽष्टु यमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायप्रतिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य द्वितीयः एषः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।